नमस्कार मुलांना, सर्वप्रथम तुम्हा सर्वांना हिंदू नववर्षाच्या तसंच गुढीपाडव्याच्या हार्दिक हार्दिक शुभेच्छा. मुलांना, तुम्हाला माहिती आहे की आज आपलं मराठी नवीन वर्षाची सुरुवात होत असते आणि आजचा दिवस आहे गुढीपाडवा. आजचा दिवस खूप आपल्यासाठी महत्त्वाचा आहे, कारण जसं मी आता सांगितलं की नवीन वर्षाची सुरुवात आजपासून होते आहे. त्यासाठी आपण स्वागतासाठी आपल्या घरी गुढी उभारलेली आहे. त्यासाठी कडुलिंब, आंब्याची पानं ही सगळी आपण घेतलेली आहे, बरोबर आहे? तसंच आणखी महत्त्वाचं म्हणजे आजपासून श्रीरामाचं आणि देवीचं चैत्रीय नवरात्र सुरू होतं. आजपासून म्हणजेच गुढीपाडवा ते रामनवमी हे 9 दिवस आता आपल्याकडे नवरात्र असणार आहे. याचं वैशिष्ट्य आणखी काय आहे, तर आपण हे 9 दिवस रामरक्षेचं पुरश्चरण करणार आहोत. म्हणजे काय, तर रामरक्षाचं कवच आपल्या भोवती निर्माण व्हावं, श्रीरामाची रक्षा आपल्याला मिळावी, यासाठी आपण श्रीरामाची प्रार्थना करायची आहे. मग ते कसं करायचं, तर एका ठरलेल्या वेळी घरातल्या सगळ्यांनी किंवा ज्यांना शक्य आहे त्यांनी एकत्र यायचं आहे. रोज ठरलेली वेळ आणि ठरलेली जागा, एका जागी बसायचं आहे, ताड बसायचं, डोळे बंद करून श्रीरामाचं ध्यान आपल्यासमोर आणायचं आणि सगळ्यात पहिले संपूर्ण रामरक्षा म्हणायची आहे. त्यानंतर श्लोक क्रमांक 4 ते 9, जे जिथपासून आपल्याला शरीराचं पूर्ण वर्णन आहे, रामाने आपल्या कुठल्या अवयवाचं कसं रक्षण करावं याचा त्या श्लोकांमध्ये जे वर्णन आहे, ते श्लोक आपल्याला 10 वेळा म्हणायचे आहे आणि त्यानंतर शेवटी पुन्हा एकदा रामरक्षा पूर्ण म्हणायची आहे. अशा पद्धतीने आजपासून रामनवमीपर्यंत आपल्याला हे कवच आपल्या भोवती निर्माण करायचं आहे. तर मग त्यांनी काय होईल, तर तुम्हाला माहिती आहे आजच्या आपल्या अवतीभोवती जे काही वातावरण आहे, आपल्याला भोवती जे कवच निर्माण करायचं आहे, त्यासाठी हे सगळं खूप आवश्यक आहे. तर मग आजपासून आपण सुरुवात करूया. तर तयार आहात सगळे? मग आता ताठ बसा, डोळे बंद करा आणि रामाचं ध्यान आपल्या पुढे आणा. पुन्हा एकदा तुम्हा सर्वांना नवीन वर्षाच्या शुभेच्छा. नमस्कार. श्री गणेशाय नमः. अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः, श्रीसीतारामचन्द्रो देवता, अनुष्टुप्छन्दः, सीताशक्तिः, श्रीमद्हनुमानकीलकं, श्रीरामचन्द्रप्रीत्यर्थे जपेद्विनियोगः. अथ ध्यानं. ध्यायेदाजानुबाहुं धृतशरधनुष्यं बद्धपद्मासनस्थं पीतं वासोवसानं नवकमलदल स्पर्धिनेत्रं प्रसन्नं वामां कारूढसीता मुखकमलमिलल् लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुर्जटा मण्डनं रामचन्द्रम्. इति ध्यानम्. चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासितूणधनुर्बाणं पाणिन्नक्तं चरान्तकं स्वलीलया जगत्रातुमाविर्भूतमजं विभुं. रामरक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदां. शिरो मे राघवः पातु भालं दशरथात्मजा. कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुतिः. घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः. जिह्वा विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धो दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामजग्नजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशः कटिः पातु सक्थिनी हनुमत्प्रभु। ऊरु रघूत्तमः पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृतः पातु जङ्घे दशमुखान्तकः। पादौ विभीषणश्रीद पातु रामोऽखिलं वपुः। एतां रां बलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योम चारिण छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन्। नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति। जगज्जैत्रेकमन्त्रेण रामनाम्नाभिरक्षितं। यः कण्ठे धारयेत्तस्य करस्था सर्वसिद्धया। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत्। अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम्। आदिष्टवान्यथा स्वप्ने राम रक्षामि मां हरा। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आरामकल्पवृक्षाणां विरामः सकलां पदाम्। अभिरामश्रीलोकानां श्रीराम श्रीमानसन प्रभु। तरुणौ रूपसम्पन्नौ सुकुमारो महाबलो। पुण्डरीकविशालाक्षो क्षीरकृष्णाजिनाम्बरो। फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ। पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ। शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां। रक्षः कुलनिहन्तारो त्रायेतान्नौ रघुत्तमौ। आतसज्जधनुषा विषस्पृशा वक्षया शुगनिसङ्गसङ्गिनौ। रक्षणाय मम रामलक्ष्मणावग्रतः पथि सदैव गच्छतां। सन्नद्धः च कवची गड्गी चापबाणोधरो युवा। गच्छन् मनोरथोऽस्माकं रामः पातु स लक्ष्मणः। रामो दाशरथी शूरो लक्ष्मणानुचरो बली। काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः। वेदान्तो वेद्यो यज्ञेश पुराणपुरुषोत्तमः। जानकीवल्लभः श्रीमान् अप्रमेयपराक्रमः। इत्येतानि जपेन्नित्यं मद्भक्तः श्रद्धयान्वितः। अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः। रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं। स्तुवन्ति नामभिर्दैवैर्न ते संसारिणो नरः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं। काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं। राजेन्द्रं सत्यसन्धं दशरथदयनं श्यामलं शान्तमूर्तिं। वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचन्द्राय वेधसे। रघुनाथाय नाथाय सीतायाः पतये नमः। श्रीराम राम रघुनंदन राम राम, श्रीराम राम भरताग्रज राम राम, श्रीराम राम रणकर्कश राम राम, श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्रचरणौ मनसा स्मरामि, श्रीरामचन्द्रचरणौ वचसा गृह्णामि, श्रीरामचन्द्रचरणौ शिरसा नमामि, श्रीरामचन्द्रचरणौ शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः, स्वामी रामो मत्सखा रामचन्द्रः, सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा, पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं, कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं, वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। आपदापहर्तारं दातारं सर्वसम्पदां, लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। भर्जनं भवबीजानाम् अर्जनं सुखसम्पदां, तर्जनं यमदूतानां राम रामेति गर्जनम्। रामो राज्यमणि सदा विजयते, रामं रमेशं भजे। रामेणाभिहता निशाचरचमू रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं, रामस्य दासोऽस्म्यहं। रामे चित्तलयः सदा भवतु मे, भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे, सहस्रनाम तत्तुल्यं राम नाम वरानने। रामरक्षां पठेत् प्राज्ञा पापघ्नीं सर्वकामदां, शिरो मे राघवः पातु भालं दशरथात्मजा, कौसल्येयो दृशो पातु विश्वामित्रप्रियश्रुतिः, घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः, जिह्वा विद्यानिधिः पातु कण्ठं भरतवन्दितः, स्कन्धो दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः, करौ सीतापतिः पातु हृदयं जामजज्ञजित्, मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः, सुग्रीवेशः कटिः पातु सक्थिनी हनुमत्प्रभु, ऊरू रघूत्तमः पातु रक्षः कुलविनाशकृत्, जानुनी सेतुकृतः पातु जङ्घे दशमुखान्तकः, पादौ विभीषणश्रीद पातु रामोऽखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृती पठेत्, सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। रामरक्षां पठेत् प्राज्ञा पापघ्नीं सर्वकामदां, शिरो मे राघवः पातु भालं दशरथात्मजा, कौसल्येयो दृशो पातु विश्वामित्रप्रियश्रुतिः, घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वा विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धो दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करो सीतापतिः पातु हृदयं जामजज्ञजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशः कटिः पातु सक्थिनी हनुमत्प्रभु। ऊरू रघूत्तमः पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृतः पातु जङ्घे दशमुखान्तकः। पादौ विभीषणश्रीद पातु रामोऽखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृती पठेत्। सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। रामरक्षां पठेत् प्राज्ञा पापघ्नीं सर्वकामदां। शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशो पातु विश्वामित्रप्रियश्रुति। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वा विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धो दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करो सीतापतिः पातु हृदयं जामजज्ञजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशः कटिः पातु सक्थिनी हनुमत्प्रभु। ऊरू रघूत्तमः पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृतः पातु जङ्घे दशमुखान्तकः। पादौ विभीषणश्रीद पातु रामोऽखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृती पठेत्। सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। रामरक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदां। शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशो पातु विश्वामित्रप्रियश्रुतिः। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वा विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धो दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करो सीतापतिः पातु हृदयं जामजज्ञजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशः कटिः पातु सक्थिनी हनुमत्प्रभु। ऊरू रघूत्तमः पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृतः पातु जङ्घे दशमुखान्तकः। पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृती पठेत्। सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। रामरक्षां पठेत् प्राज्ञा पापघ्नीं सर्वकामदां। शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशो पातु विश्वामित्रप्रियश्रुतिः। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वा विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धो दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करो सीतापतिः पातु हृदयं जामजज्ञजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशः कटिः पातु। सक्थिनी हनुमत्प्रभु। ऊरु रघुत्तमः पातु रक्ष कुलविनाशकृत् जानुनी सेतुकृतः पातु जङ्घे दशमुखान्तकः। पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः। एतां रां बलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। रामरक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदां। शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशो पातु विश्वामित्रप्रियः श्रुतिः। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वा विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धो दिव्यायुधः पातु भुजो भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामजज्ञजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशकटिः पातु सक्थिनी हनुमत्प्रभु। ऊरु रघुत्तमः पातु रक्ष कुलविनाशकृत् जानुनी सेतुकृतः पातु जङ्घे दशमुखान्तकः। पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। रामरक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदां। शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशो पातु विश्वामित्रप्रियश्रुतिः। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वा विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धो दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामजग्नजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशः कटिः पातु सक्थिनी हनुमत्प्रभु। ऊरु रघुत्तमः पातु रक्ष कुलविनाशकृत् जानुनी सेतुकृतः पातु जङ्घे दशमुखान्तकः। पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। रामरक्षा पठेत् प्राज्ञा पापघ्नीं सर्वकामदां। शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशो पातु विश्वामित्रः प्रियश्रुतिः। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वा विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामजग्नजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशः कटिः पातु सक्थिनी हनुमत्प्रभु। ऊरु रघुत्तमः पातु रक्ष कुलविनाशकृत् जानुनी सेतुकृतः पातु जङ्घे दशमुखान्तकः। पादौ विभीषणश्रीधः पातु रामोऽखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। रामरक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदां। शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशो पातु विश्वामित्रः प्रियश्रुति। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वा विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करो सीतापतिः पातु हृदयं जामजघ्नजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशः कटिः पातु सक्थिनी हनुमत्प्रभु। ऊरू रघूत्तमः पातु रक्षकुलविनाशकृत्। जानुनी सेतुकृतः पातु जङ्घे दशमुखान्तकः। पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः। एतां रां बलोपेतां रक्षां यः सुकृती पठेत्। सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। रामरक्षां पठेत् प्राज्ञा पापघ्नीं सर्वकामदां। शिरो मे राघवः पातु भालं दशरथात्मजा। कौसल्येयो दृशो पातु विश्वामित्रप्रियश्रुतिः। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वा विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धो दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करो सीतापतिः पातु हृदयं जामजघ्नजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशः कटिः पातु सक्थिनी हनुमत्प्रभु। ऊरू रघूत्तमः पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृतः पातु जङ्घे दशमुखान्तकः। पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृती पठेत्। सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। श्रीगणेशाय नमः। अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुपछन्दः सीताशक्तिः श्रीमद्हनुमानकीलकं श्रीरामचन्द्रप्रीत्यर्थे जपे विनियोगः। अथ ध्यानं। ध्यायेदाजानुबाहुं धृतशरधनुष्यं बद्धपद्मासनस्थं पीतं वासोवसानं नवकमलदल स्पर्धिनेत्रं प्रसन्नं वामां कारूढसीता मुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुर्जटां मण्डनं रामचन्द्रम् इति ध्यानम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासीतूढधनुर्बाणं पाणिन्नक्तञ्चरान्तकं स्वलीलया जगत्रातु माविर्भूतमजं विभूत्। रामरक्षां पठेत् प्राज्ञा पापघ्नीं सर्वकामदां। शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशो पातु विश्वामित्रप्रियश्रुति। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वा विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धो दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामजघ्नजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशकटिः पातु सक्थिनी हनुमत्प्रभु। ऊरु रघूत्तमः पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृतः पातु जङ्घे दशमुखान्तकः। पादौ विभीषणश्रीधः पातु रामोऽखिलं वपुः। एतां रां बलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योम चारिण छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति। जगज्जैत्रेकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत्तस्य करस्था सर्वसिद्धया। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरा। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आरामकल्पवृक्षाणां विरामः सकलां पदाम्। अभिरामस्त्रिलोकानां रामः श्रीमानसनः प्रभु। तरुणो रूपसम्पन्नो सुकुमारो महाबलो। पुण्डरीकविशालाक्षो चीरकृष्णाजिनाम्बरो। फलमूलाशिनो दान्तो तापसौ ब्रह्मचारिणो। पुत्रौ दशरथस्यैतौ भ्रातरो रामलक्ष्मणौ। शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां। रक्षः कुलनिहन्तारो त्रायेतान्नो रघुत्तमो। आत्तसज्जधनुषा विषस्पृशा वक्षया शुगनिसङ्गसङ्गिनो। रक्षणाय मम रामलक्ष्मणावग्रथ पथि सदैव गच्छतां। सन्नद्धगवची खड्गी चापबाणोधरो युवा। गच्छन् मनोरथोऽस्माकं रामः पातु स लक्ष्मणः। रामो दाशरथिः शूरो लक्ष्मणानुचरो बली। काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः। वेदान्तो वेद्यो यज्ञेशः पुराणपुरुषोत्तमः। जानकीवल्लभः श्रीमान् प्रमेयपराक्रमः। इत्येतानि जपे नित्यं मद्भक्तं श्रद्धयान्वितः। अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः। रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं। स्तुवन्ति नामभिर्दैवैर्न ते संसारिणो नरः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं। काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं। राजेन्द्रं सत्यसन्धं दशरथदयनं श्यामलं शान्तमूर्तिं। वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचन्द्राय वेधसे। रघुनाथाय नाथाय सीतायाः पतये नमः। श्रीराम राम रघुनन्दन राम राम। श्रीराम राम भरताग्रज राम राम। श्रीराम राम रणकर्कश राम राम। श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्रचरणो मनसा स्मरामि। श्रीरामचन्द्रचरणो वचसा गृणामि। श्रीरामचन्द्रचरणो शिरसा नमामि। श्रीरामचन्द्रचरणो शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रा, स्वामी रामो मत्सखा रामचन्द्रा, सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा, पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं, कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं, वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। पूजन्तं राम रामेति मधुरं मधुराक्षरम्, आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। आपदामहर्तारं दातारं सर्वसम्पदां, लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानाम् अर्जनं सुखसम्पदां, तर्जनं यमदूतानां राम रामेति गर्जनम्। रामो राज्यमणि सदा विजयते, रामं रमेशं भजे। रामेणाभिहता निशाचरचमू, रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं, रामः सदा सोऽस्मयं। रामे चित्तलयः सदा भवतु मे, भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे, सहस्रनाम तत्तुल्यं राम नाम वरानने। इति श्री बुधकौशिकविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णं। श्री सीतारामचन्द्रार्पणमस्तु। श्री मारुती स्तोत्र। भीमरूपी महारुद्रा वज्र हनुमान मारुती, वनारी अंजनी सूता रामदूता प्रभंजना, महाबळी प्राणदाता सकळा उठवी बळे, सौख्यकारी शोकहारी हर्ता धूर्त वैष्णव गायका, दीनानाथा हरिरूपा सुंदरा जगदांतरा, पाताल देवता हंता भव्य सिंदूरलेपना, लोकनाथा जगन्नाथा प्राणनाथा पुरातना, पुण्यवंता पुण्यशीला पावना परितोषका, ध्वजांगे उचली बाहो आवेशे लोटला पुढे, काळाग्नी काळ रुद्राग्नी देखता कापती भये, ब्रह्मांडे मायली नेणो आवळे दंतपंगती, नेत्राग्नी चालिला ज्वाळा भ्रुकुटी ताठिल्या बळे, पुच्छते मुरडिले माथा किरीटी कुंडले बरी, सुवर्णकटिका सोटी घंटा किणकिणी नागरा, ठकारे पर्वता ऐसा नेटका सडपातळू, चपळांग पाहता मोठे महाविद्युल्लते परी, कोटीच्या कोटी उड्डाणे झेपावे उत्तरेकडे, मंद्रांद्री सारिखा द्रोणू क्रोधे उत्पाटिला बळे, आणिला मागुती नेला आला गेला मनोगती, मनासी टाकिले मागे गतीसी तुळणा नसे, अणुपासोनी ब्रह्मांडा एवढा होत जातसे, तयासी तुळणा कोठे मेरू मंदार धाकुटे, ब्रह्मांडा भोवते वेढे वज्रपुच्छे करू शके, तयासी तुळणा कैची ब्रह्मांडी पाहता नसे, आरक्त देखिले डोळा ग्रासिले सूर्यमंडळा। वाढता वाढता वाढे भेदिले शून्यमंडळा। धन धान्य पशु वृद्धी पुत्र पौत्र समस्तही। पावती रूप विद्यादि स्तोत्र पाठे करोनिया। भूत प्रेत संबंधादि रोग व्याधी समस्तही। नासती तुटती चिंता आनंदे भीमदर्शने। हे धरा पंधरा श्लोकी लाभली शोभली बरी। दृढ देहो निसंदेहो संख्या चंद्र कळा गुणे। रामदासी अग्रगणु कपिकुळासी मंडणु। रामरूपी अंतरात्मा दर्शने दोषनासती। इति श्रीरामदासकृतं संकटनिरसनं मारुतिस्तोत्रं सम्पूर्णम्। जय जय रघुवीर समर्थ।